महादेवस्य विस्मरणशीलता। तलपुरग्रामस्थस्य जगन्नाथस्य 4 पुत्राः आसन्। तेषु महादेवः कनिष्ठः। ज्येष्ठाः 3 अपि महता कष्टेन विद्याभ्यासं कृत्वा जीवननिर्वहणं कुर्वन्ति स्म। महादेवः विद्याभ्यासार्थं बहु प्रयत्नं कृतवान्, परन्तु सः स्वकीये प्रयत्ने विफलः जातः। तस्य कारणं महादेवस्य महती विस्मरणशीलता। क्रीडामग्नः सः कदाचित् भोजनं कर्तुम् अपि विस्मरति स्म। भोजनं कृत्वा भोजनं कृतं वा न वा इति न स्मरति स्म। अज्ञात्वा माता भोजनार्थम् आह्वयति चेत् पुनः आगत्य सः भोजनं करोति स्म। वस्तूनि आनेतुम् आपणं गतः सः आनेतव्यं विस्मृत्य अन्यदेव किञ्चित् आनयति स्म। महादेवस्य विस्मरणशीलत्वं मातापित्रोः चिन्तायाः कारणम् अभवत्। यद्यपि मातापितृभ्यां महान् प्रयत्नः कृतः, तथापि महादेवस्य स्मरणशक्तिः न प्रवृद्धा। महादेवस्य 18 वर्षाणि अभवन्, किन्तु सः विस्मरणशीलताविषये यथा पूर्वम् एव आसीत्। अतः तस्य एतादृशीं स्थितिं दृष्ट्वा मातापितरौ बहु दुःखितौ। महादेवस्य अग्रजाः एतत् ज्ञात्वा मातापितरौ उद्दिश्य, वयं तु सुखेन स्मः, अस्मदीयं 20 एकर् परिमितं क्षेत्रं महादेवाय दद्मः। तस्मात् क्षेत्रात् किञ्चिदपि भागं वयं न इच्छामः। भवन्तौ चिन्तां न कुरुताम् इति सान्त्वनवचनानि उक्तवन्तः। एतत् श्रुत्वा मातापितरौ पुत्रान् उद्दिश्य, विस्मरणशीलम् एतं जनाः सुलभतया वञ्चयितुं शक्नुवन्ति। यावत् आवां भवावः तावत् तु चिन्ता नास्ति। भवन्तः कियत्कालम् एतस्य योगक्षेमं द्रष्टुं शक्नुवन्ति। प्रौढः पुत्रः स्वस्य योगक्षेमविषये स्वयमेव चिन्तयेत् इति दुःखेन उक्तवन्तौ। कदाचित् तलपुरग्रामं प्रति कश्चित् यतिः आगतवान्। सर्वविधाः समस्याः अपि यतिः परिहर्तुं शक्नोति इति जनाः वदन्तः आसन्। तत् श्रुत्वा महादेवस्य मातापितरौ यतिना मिलित्वा महादेवस्य विषयं निवेदितवन्तौ। तदा यतिः उक्तवान्, तम् अत्र आनयन्तु। तस्य विस्मरणशीलत्वं निवारयितुम् उपायः अस्ति वा न वा इति परिशील्य वदिष्यामि इति। अनन्तरदिने महादेवः मातापितृभ्यां सह यतेः समीपं गतवान्। यतिः महादेवं पुष्पवृक्षस्य समीपं नीतवान्। तस्मिन् वृक्षे पीतवर्णीयानि पुष्पाणि आसन्। वृक्षस्य शाखायां सर्वत्र कण्टकानि आसन्। यतिः महादेवम् उद्दिश्य, भोः, भवान् वृक्षम् आरुह्य 12 एव पुष्पाणि निष्कासयतु। कण्टकानि यथा न पीडयेयुः तथा जागरूकः भवतु। अनन्तरं भवतः विस्मरणशीलत्वं निवारयितुम् उत्तमम् औषधं सूचयिष्यामि इति उक्तवान्। महादेवः 8 एव पुष्पाणि निष्कास्य यतये दत्तवान्। महादेवः स्वेन कति पुष्पाणि निष्कासनीयानि आसन् इति एव विस्मृतवान् आसीत्। पुष्पाणि अजागरूकतया निष्कासितानि इति कारणात् तस्य अङ्गुलीषु व्रणः जातः आसीत्। ततः रक्तम् अपि निस्सरति स्म। यतिः एतत् सर्वं दृष्ट्वा, हा हन्त, कण्टकैः व्रणः अभवत् वा? मया उक्ताः सूचनाः भवता न अनुसृताः। अतः भवतः महत् कष्टम् आपतितम् अस्ति। एतस्य वृक्षस्य कण्टके विषम् अस्ति। तद्विषं विलम्बेन प्रभावं जनयिष्यति। उत्तमा चिकित्सा न कार्यते चेत् वर्षाभ्यन्तरे लघुरोगस्य कारणात् अपि भवतः प्राणाः निर्गमिष्यन्ति।
इति उक्तवान्। तदा महादेवः महतीं चिन्तां प्राप्नुवन्, एषः विषयः आरम्भे एव सूचनीयः आसीत् भवता। तदा अहं जागरूकतया कार्यम् अकरिष्यम्। अहं विस्मरणशीलः इति ज्ञात्वापि भवान् किमर्थं मां तत् कार्यम् उक्तवान् इति पृष्टवान्। तत् श्रुत्वा यतिः मृदु हसन्, तत्सर्वम् इदानीं न आवश्यकम्। अहम् इदानीं भवते 10 गुलिकाः ददामि। प्रतिदिनं 2 वारं भोजनानन्तरम् एकैकां गुलिकां स्वीकरोतु। अधुना 8 पुष्पाणि निष्कासितवान् खलु, तानि सायं शिवदेवालयाय ददातु। एवम् एव 5 दिनानि प्रतिदिनम् अपि 8 पुष्पाणि देवालयाय ददत् भवतु। इतः परं यदा कदापि हस्ते कण्टकं लग्नं यथा न भवेत् तथा जागरूकः भवतु इति अवदत्। स्वामिन्, अहं विस्मरणशीलः अस्मि, अतः एतत् सर्वं मम मात्रे निवेदयतु, सा तद्विषये चिन्तयिष्यति इति उक्तवान् महादेवः। यतिः तथा कर्तुं न शक्यते इति वदन् इव शिरः चालयित्वा, एतं विषयं मां भवन्तं च विहाय तृतीयः जानाति चेत् औषधं फलं न ददाति। अतः सर्वं भवता एव करणीयम्। भवता किं करणीयमिति पुनः अपि वदामि, शृणोतु तावत्। अनन्तरं पुनः किं करणीयमिति न प्रष्टव्यम् इति उक्तवान्। महादेवः एतत् अङ्गीकृतवान्। अनन्तरं यतिः तेन किं किं करणीयम् इति विस्तरेण पुनः बोधितवान्। ततः तं मातापितृभ्यां समर्पितवान्। अनन्तरं ते गतवन्तः। ततः 5 दिनानाम् अनन्तरं महादेवः मातापितृभ्यां सह यतेः समीपम् आगत्य, स्वामिन्, यथा भवता उक्तं तथा एव सर्वम् अनुष्ठितम्। इतोपि किं करणीयमिति सूचयित्वा मम भीतिं निवारयतु इति उक्तवान्। इतः परं सर्वे जानन्ति चेत् चिन्ता नास्ति। भवान् किं कृतवान् इति सर्वं वदतु इति कथितवान् यतिः। अहं प्रतिदिनं 2 वारं भोजनानन्तरं गुलिकाः स्वीकृतवान्। एवं 5 दिनानि निरन्तरं कृतवान्। प्रतिदिनं 8 पुष्पाणि उत्पाट्य सायं देवालये दत्तवान्। एकदापि कण्टकैः पीडितः न अभवम् इति उक्तवान् महादेवः। अहं सन्तुष्टः। 5 दिनेभ्यः पूर्वं केवलं 2 वारम् उक्त्वा सूचनाः स्मरणे स्थापयित्वा पालितवान् अस्ति एषः। अतः एतस्य स्मरणशक्तिः प्रवृद्धा इत्येव खलु सिद्ध्यति इति सन्तोषेण उक्तवान् यतिः। महादेवस्य मातापितरौ आश्चर्येण, भवता उक्तं सत्यमेव। भवता कीदृश्यः गुलिकाः दत्ताः इति वयं न जानीमः। एताः गुलिकाः अपूर्वाः एव। एतस्य मस्तिष्कस्य उपरि तेन महान् प्रभावः जातः अस्ति इति उक्तवन्तौ। तदा यतिः हसन्, महादेवस्य स्मरणशक्तिवर्धने मम गुलिकाभिः कोऽपि प्रभावः न कृतः। वस्तुतः भवतोः एव दोषः अस्ति अत्र। अतः एव महादेवः तथा वर्धितः आसीत् इति महादेवस्य मातापितरौ अवदत् यतिः। अनन्तरं वस्तुस्थितिं विवृण्वन् सः, सर्वेषु भगवता दत्ता बुद्धिः समानरीत्या भवति एव। केचन आलस्येन तस्याः उपयोगम् अकुर्वन्तः सर्वदा अन्यान् एव अवलम्बन्ते। आलस्येन कीदृशी हानिः भवति इति ते लघुवयसि न अवगच्छन्ति। अतः एव उपेक्षया व्यवहरन्ति। गच्छता कालेन तदर्थं पश्चात्तापम् अनुभवन्ति। महादेवस्य स्थितिः अपि एषा एव। वस्तुतः महादेवः अपि बुद्धिमान् एव, परन्तु अलसः। अतः एव तस्य विस्मरणशीलता प्रवृद्धा। अद्यपर्यन्तं स्वस्य विस्मरणशीलताकारणेन तेन महान् क्लेशः कोऽपि न अनुभूतः।
परन्तु अधुना स्वकीयं विस्मरणशीलत्वं स्वीयान् प्राणान् एव अपहरति इति यदा सः ज्ञातवान् तदा स्वस्य स्मरणशक्तेः उपयोगं कृतवान् सः। महादेवस्य स्मरणशक्तिदोषः अस्ति उत अपेक्षालस्यादयः सन्ति इति निश्चेतुम् एव अहं 5 दिनानि तस्मिन् मरणभीतिम् उत्पादितवान्। इदानीं तु सिद्धं यत् तस्य विस्मरणशीलता नास्ति इति। अतः तदीयम् एकत्रयपरिमितं क्षेत्रम् अपि तस्य भ्रातृभ्यः एव दत्त्वा तेषां कृपाश्रये येषः जीवननिर्वहणं यथा कुर्यात् तथा व्यवस्थां कुर्वन्तु। सर्वं क्षेत्रं महादेवाय दातव्यमिति योजना सर्वथा अनुचिता। तां योजनां त्यजन्तु भवन्तः इति उक्तवान्। एतत् श्रुत्वा महादेवः प्रयत्नेन स्मरन् मम अंशः 5 एकर् परिमितः न तु एकर्त्रयमितः इति उक्तवान्। एतत् श्रुत्वा यतिः सन्तोषेण करताडनं कुर्वन् मातापितरौ उद्दिश्य क्षेत्रं कियदस्ति, स्वकीयः अंशः कियत् इत्यादिकम् अपि सम्यक् स्मरति महादेवः। एतस्मात् अपि दृढीकृतम् अभवत् खलु एतस्य विस्मरणशीलता नास्ति इति उक्तवान्। अग्रे कदापि विस्मरणं महादेवं न अपीडयत्। कथा समाप्ता।